हरि ओम् नमस्कारः। एकः देशः। तस्य देशस्य एकः राजा अपि आसीत्। सः राजा यद्यपि बहु सम्यक् देशस्य परिपालनं करोति, तथापि सः राज्यभोगेषु आशावान् आसीत्। शत्रुदेशस्य सम्पदपहारः एव तस्य प्रथमं लक्ष्यम्। अतः सः शत्रुं जयति, जित्वा तेषां सम्पदं प्राप्नोति तथा आनन्दम् अनुभवति। सः राजा सर्वदा ऐश्वर्यवत् जीवनमेव इच्छति स्म। तथा तस्य जीवनं प्रचलति। एकदा सः राजा मृगयार्थं वनं गतवान्। तेन सह सैनिकाः अपि गतवन्तः। कथञ्चित् तत्र सैनिकाः पृथक् गतवन्तः। एषः राजा अन्यस्मिन् मार्गे पृथक् गतवान्। अधुना राजा एकाकी एव अस्ति वने। झटिति तत्र केचन वन्यजन्तवः आगताः। तत्र तैः साकं सः एकाकी राजा युद्धं कर्तुं न शक्नोति इति कारणेन एषः राजा पलायनं कृतवान्। तथा धावित्वा तत्र एकां गुहां दृष्टवान्। गुहायाः अन्तः न किमपि आसीत्। अतः तत्र प्रविश्य शरणं प्राप्तवान्। पुनः गुहायाः द्वारमपि पिहितवान्। इदानीं रात्रौ सः राजा एकाकी एव अन्धकारे गुहायाम् आसीत्। सः राजा अन्ये सेवकाः आगमिष्यन्ति इति चिन्तयित्वा आरात्रं सः तत्रैव स्थितवान्। तत्र न किमपि आसीत्। पानार्थं जलमपि नासीत्। शयनार्थं तत्र मञ्चः अपि नासीत्। तत्र सेवां कर्तुं सेवकाः अपि नासन्। तथा एकाकी अन्धकारे आरात्रं स्थितवान्। पुनः कथञ्चित् प्रातःकाले सः अन्यैः सेवकैः सैनिकैः च दृष्टः। ततः सः प्रासादं प्राप्तवान्। अधुना सः स्वस्मिन् मञ्चे शयानः चिन्तितवान्। एतावत्पर्यन्तं राज्यसुखभोगाः एव जीवनं, तदेव लक्ष्यम् इति चिन्तितवतः राज्ञः मनसः परिणामः जातः। अधुना राजा चिन्तयति, एतद् सर्वं विना अपि जीवनं शक्यते इति सः चिन्तितवान्। तथैव यत्सर्वं तस्य समीपे प्रासादे अस्ति तत्सर्वम् अनित्यम् इत्यपि सः अवगतवान्। ततः परम् अत्र किं नित्यम् अस्ति, किं सत्यमस्ति इति ज्ञातुं मुनीनाम् आश्रयं गतवान्। तत्र सः किञ्चित् ज्ञानं प्राप्तवान्। ततः परम् अवगतवान्, राज्यसुखभोगाः सर्वे अपि अनित्याः, तदेव जीवनं नास्ति इति सः अवगतवान्। ततः परं सः राजा प्रासादं
राज्यसुखभोगान् सर्वानपि त्यक्त्वा वनं गन्तुं सिद्धः अभवत्। तत्र जनेषु केचन उक्तवन्तः, भोः राजन्, भवतः त्यागः महान् अस्ति। वयं सर्वे अपि लघुगृहं त्यक्त्वा एव गन्तुं न इच्छामः, परन्तु भवान् स्वस्य प्रासादम्, ऐश्वर्यं, राज्यसुखभोगान्, अधिकारं, राजपदवीं तथा सर्वमपि त्यक्त्वा गच्छति, अतः भवतः त्यागः महान् अस्ति इति केचन जनाः उक्तवन्तः। सः राजा उक्तवान्, नैव, भवतां त्यागस्य अपेक्षया मम त्यागः अल्पः त्यागः इति उक्तवान्। यतः अहं केवलम् एतद् राज्यं, सुखम्, अधिकारं, राजपदवीम् एव त्यक्त्वा अहं गच्छामि, परन्तु भवन्तः सर्वे अपि ब्रह्म एव त्यक्त्वा, तन्नाम सत्यमेव त्यक्त्वा निवसन्ति, अतः भवतां त्यागः एव महान् त्यागः इति सः राजा उक्तवान्। उक्त्वा वनं गतवान्। कथा समाप्ता। किं वयमपि महात्यागं कुर्वन्तः स्मः?